నా పేరు హాస్యప్రియ. మా నాన్న పేరు కళ్యాణరామ్. మా అమ్మ పేరు కృష్ణవల్లి. ఓం శ్రీ పరమ ఓం శ్రీ పరమాత్మనే ఓం శ్రీ కృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అద ప్రథమోऽధ్యాయः. అర్జున విషాద యోగः. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవः మామకాః పాండవాశ్చైవ కిమకుర్వత సంజయ. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తథా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్ పశ్యైతాన్ పాండుపుత్రాणाम् ఆచార్యమహतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युधानो विराटश्च द्रुपदश्च महारथः तुष्टकेतुश्चेकितानः काशीराज्यस्य वीर्यवान् पुरुचित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाय सान्निबोध द्विजोत्तम नायका मम सैन्यस्य कन्यार्थं तां ब्रवीमि भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामादिकर्णश्च सौभद्रश्चैव च अन्ये च बहवः शूराः मदत्ये त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं फलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां फलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा यथा भागवमस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं पुनरुत्थपितामहः सिंहनादं विरद्योच्चैः शङ्खं दद्मो प्रतापवान् ततः शङ्खाश्च वीर्यश्च पवन प्रणवान ततः शङ्खाश्च वीर्यश्च पनवानक गोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोपवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितो माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौड्रं दर्भो महाशङ्खं भीमकर्मारुकोदनः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषवैपुष्पको काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषोधार्तराष्ट्राणां दयानिभ्यधारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् अधव्यवस्थितां दृष्ट्वा धार्तराष्ट्रार्कपित्वचः प्रवृत्ते शस्त्रसम्पादे तनूर्द्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान् निरीक्ष्येऽहं योद्धुकामानवस्थितान् तैर्मया सह योद्धव्यम् अस्मिन्नरसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्
भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिता उपा उपार्तपा उपार्च पार्थ पश्यैतां समवेतात् कुरूनिति तत्र पश्यत् स्थितान् पार्थः पितॄणपितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेयः सर्वाभद्रूरवस्थितान् कृपया परया विष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच सेनयोरुभयो दृष्ट्वेमं दृष्ट्वेमं स्वजनं कृष्ण युत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुष्टशरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हस्तं वक्षैव परिदह्यते न च शक्नोम्यवस्थातुं प्रवति न च मे वरः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वां स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषां मध्ये काङ्क्षितं नः राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणां स्वाधनानि च आचार्या पितरः पुत्राः तथैव च पितामहाः मातुलाः स्वसुराः पौत्राः श्याला सम्पद्भिरस्तदा एताडहन्तु इच्छामि ततोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते इह यथार्थराष्ट्रारः पाप्रीति स्यात् जनार्दन पापमेव आश्रयेदस्म अद्वैतानाथकायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् वज्रं हि कथं हत्वा गिरस्याम माधव यद्यप्येतेन पश्यन्ति लोकोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं तदन्नग्नेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यति कुलधर्मा सनातनाः धर्मेरस्ते कुलपुत्सम् अधर्मोऽपि भवत्युता अथर्वाविर्भवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु आश्रेया जायते वर्त सक्करः सक्करो नरकायैव कुलज्ञानः कुलस्य च पतन्ति पितरो ह्येष वृत्तपिण्डोदकक्रियाः दोषैरेते कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नः कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुवा अहो बत महत्पापं कर्तुं व्यवसिता वयं यत्राज्यसुखलोभेन हर्तुं स्वचरमुद्यताः यदि भावप्रतीकारम् अशस्त्रं शस्त्रपाणयः धातराष्ट्र रणे हन्युः धातराष्ट्रस्य धार्त धातराष्ट्र रणे हन्युः धातराष्ट्राः वे हन्युः सर्वेक्षेवतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सख्ये रथोपस्थोपाविशत् विसृज्य सचरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः ఓకే. ఇది సచరం కాదు నాన్న 47 శ్లోకంలో విసృజ్య అది మళ్ళీ చెప్పు విసృజ్య సశరం చెప్పు మళ్ళీ అది विसृज्य शशरं ఆ चापं ఆ చా అన్నట్టు వినపడింది అక్కడ అదొకటి మళ్ళీ సెకండ్ శ్లోకంలో నస్తధ అది సింపుల్ గా చెప్పాలి నస్తధ దుర్యోధాలోకి రావాలి ప్రాణం అది లాస్ట్ ధాకి రాకూడదు అది బోధ సెవెంత్ శ్లోకంలో బోధ అక్కడ మహాప్రాణం మిస్ అయింది 17th శ్లోకంలో ఏంటంటే ఇక్కడ క్షస్య 17 పరమేశ్వాస క్షస్య
ఇక్కడ కూడా ఒకటి చిన్నది ఒకటి తేడా వచ్చింది. ధృష్ట ద్యుమ్నో దగ్గర కూడా ధ్రువుకు కూడా గట్టిగా కొంచెం మహాప్రాణం చెప్పు. అక్కడ చిన్న చిన్నవే ఉన్నాయి మిస్టేక్స్, పెద్దవి కాదు కానీ చిన్న చిన్నవి, అవి కూడా కొంచెం కరెక్ట్ చేసుకో. ఈ హృషికేశం తదాకిన దగ్గర కూడా కొంచెం కన్ఫ్యూజ్ అయ్యావు ఎందుకో, ఇవాళ కొద్దిగా కన్ఫ్యూజింగ్ కన్ఫ్యూజింగ్ ఉంది. ఓకే, అదర్వైజ్ మెమరీ అంతా బాగానే ఉంది. ఓకేనా? ఓకే.